यस्मिन् सर्वं यतः सर्वं सर्वदृक्तथा सर्वभावपदातीतं स्वात्मानं तं स्मराम्यहम्। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। मङ्गलाचरणम् इति विषये अस्माभिः पूर्वं दृष्टमेव। अत्र भगवद्गीता भाष्यस्यापि मङ्गलाचरणम् अस्माभिः द्रष्टुं शक्यते। तत्र नारायणः परो व्यक्तात् अण्डमव्यक्तसम्भवम् अण्डस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी इत्येवं रीत्या महाभारते विद्यमानश्लोकमेव मङ्गलाचरणत्वेन आचार्यैः स्वीकृतं। तत्र पदच्छेदः नारायणः परः अव्यक्तात् अण्डम् अव्यक्तसम्भवम्। अत्र अव्यक्तसम्भवम् इत्यत्र अव्यक्तात् सम्भवः यस्य तत् इति बहुव्रीहिसमासः अस्ति, अथवा अव्यक्तात् सम्भूतं तत्पुरुषार्थे प्रयुक्तम्। अण्डस्य अन्तः तु इमे लोकाः सप्तद्वीपाः यस्यां स सप्तद्वीपा बहुव्रीहि च मेदिनी सप्तद्वीपा मेदिनी। अन्वयः नारायणः अव्यक्तात् परः अव्यक्तसम्भवम् अण्डम् अण्डस्य अन्ते तु इमे लोकाः सप्तद्वीपा च मेदिनी सन्ति इति। अत्र नारायणः परमात्मा यम् एकं ध्यात्वा जन्तुः मुच्यते। एवञ्च परः नारायणः परः सर्वस्मात् परः। अधुना अयल्लोकः स्वर्गलोकः अन्तरिक्षादिलोकाः सन्ति, तदपेक्षया अपि नारायणः परः। अथवा पञ्चभूतानि यानि सन्ति तदपेक्षया अपि नारायणः परः। शरीरादीनि यानि सन्ति इन्द्रियाणि वा शरीरं वा यदस्ति तदपेक्षया सः नारायणः परः। आहत्य अनात्मवस्तुनः अपेक्षया नारायणः परः आत्मस्वरूपभूतः परमात्मा इत्युक्तम्। एवञ्च अव्यक्तात् कस्मात् परः अव्यक्तादपि परः। न केवलं चराचरादि स्वरूपयुत जगतः अपेक्षया नारायणः परः, किन्तु अव्यक्तापेक्षयापि मूलप्रकृतिः या अस्ति तस्यापेक्षयापि नारायणः परः। मूलप्रकृतिः इतोपि न व्यक्ता, यथा साङ्ख्येऽपि उच्यन्ते त्रिगुणात्मिका सा प्रकृतिः त्रिगुणात्मिका, त्रिगुणानां साम्यावस्था। इतोपि सृष्टिः न अभवत्, ततोपि पूर्वं सृष्टेः प्राक् या अवस्था आसीत् मायायाः सा एव अव्यक्तपदेन उच्यते। एवम् अव्यक्तादपि परः सः परमात्मा, अव्यक्तादपि परः नारायणः। अव्यक्तं माया प्रकृतिः मूलप्रकृतिः अविद्या इत्यादिरूपेण उच्यते। एवञ्च अव्यक्तसम्भवम् अव्यक्तात् किञ्चिदुत्पद्यते तत् अण्डम् अव्यक्तसम्भवम् अण्डम्। प्रकृतिः ब्रह्माण्डम् उत्पादयति। प्रकृतिः ब्रह्माण्डम् उत्पादयति इत्युक्ते सा स्वीयशक्त्या ब्रह्माण्डम् उत्पादयति इति न। सृष्टिरपि परमात्मा यत्ता एव। आत्मनः आकाशः सम्भूतः आकाशाद् वायुः वायोरग्निः
अग्नेरापः अद्भ्यः पृथिवी इत्यादिरूपेण परमात्मनः सकाशादेव सृष्टेः आरम्भः उच्यते। एवं तत्र माया या अस्ति सा परिणाम्यपादानकारणं मायायाः इत्युच्यते। सा माया परिणाम्यपादानकारणा। एवञ्च अभिन्ननिमित्तोपादानकारणं तु परमात्मनः ब्रह्मणः एव इति औपनिषत् सिद्धान्तः। एवम् अतः परिणाम्यपादानकारणत्वेन स्वीकृत्य सा माया ब्रह्माण्डम् उत्पादयति। अव्यक्तसम्भवम् अण्डम् इत्युक्तम्। अण्डस्य अन्तः इमे लोकाः स्वर्गादयः 14 भुवनानि स्थितानि सन्ति। एवञ्च 7 द्वीपा मेदिनी क्षीरक्षारादि समुद्रयुता मेदिनी स्थिता अस्ति। नाम भूमण्डलम् अस्ति। नारायणः, अत्र नारायणः परोव्यक्तात् इति, अव्यक्तादपि अतीतः इत्युक्तम्। तत्र नारायण इति पदस्य अर्थाः अनेके सन्ति। सर्वत्र शास्त्रेषु नारायण इति पदस्य निर्वचनं क्रियते। नारायण इति महाभारते नारायणामयनं यस्मात् तस्मात् नारायणस्मृतः समस्त जीवानाम् आश्रयः अतः नारायण। एवं मनुस्मृतावपि आपो नाराः इति प्रोक्ता आपो वै नरसूनवः ता यदस्यायतनं पूर्वं तेन नारायणस्मृतः। नार नाम जलम्। तस्य 10 अवतारेषु जलमेव तस्य आद्य आश्रयभूतमासीत्। अतः नारायणः इति सः प्रसिद्धः इति मनुस्मृतम्। एवञ्च विष्णुपुराणे नाराणां जीवसङ्घानाम् अयनत्वात् नारायणः समस्तजीवीनां परम आश्रयभूतः सः अतः नारायणः इति उक्तम्। सर्वत्र ब्रह्मसूत्रभाष्यादिषु अस्माभिः मङ्गलाचरणं कृतं नैव दृश्यते, किन्तु भगवद्गीतायाः मङ्गलाचरणम् अस्ति। अत्र विषयनिर्देशपूर्वकमेव साक्षात् शास्त्रारम्भणं क्रियते। एवञ्च तेन च परमात्मनः स्मरणमपि भवति। एवं स सृष्ट्वेदं जगत् तस्य स्थितिं च चिकीर्षुः मरीच्यादीन् अग्रे सृष्ट्वा प्रवृत्तिलक्षणं प्रजापतिं प्रवृत्तिलक्षणं धर्मं ग्राहयामास वेदोक्तम् इत्येवं रीत्या उपोद्घातभाष्यस्य आरम्भः। तत्र स भगवान् सृष्ट्वेदं जगत्। भग इति पदस्य षड्शक्तियुक्तः यः सः भग इति शब्दवाच्यः इति अस्माभिः पूर्वं दृष्टं। यथा ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसः श्रियः इत्यादिरूपेण षट् गुणाः सन्ति परमात्मा। अत एव भग इत्युक्तं। सः भगवान् तादृशः षड्धर्मयुक्तः भगवान् उक्तरीत्या नारायणाख्यः सः भगवान् इदं जगत् सृष्ट्वा। सः परमात्मा जगतः कर्ता वा? तर्हि पूर्वम् अव्यक्तात् अण्डसम्भवम् इत्यागतमासीत् खलु इत्युक्ते सत्यं। तत्र पूर्वमुक्तरीत्या अभिन्ननिमित्तोपादानं
परमात्मनः एवञ्च परिणामिपदानकारणं मायायाः यत् परिणमते त्रिगुणात्मका मायाया अस्ति सा जगदाकारेण परिणमते किन्तु अधिष्ठानतत्त्वभूतं तु परमात्मा एव। एवञ्च सृष्टेः अत एव अव्यक्तात् परः इत्यपि उक्तं। तत्र श्रुतावपि सृष्टेः प्राक् इदं सर्वं सन्मात्रमासीदित्येव उच्यते। सदैव सौम्य इदमग्रासीत् एकमेवाद्वितीयम् अद्वयं स्वरूपभूतमासीत्। अत एव तत्र परमात्मनः एव जगत्कारणत्वम् अस्माभिः सर्वत्र श्रूयते एवञ्च इष्टञ्च। एवञ्च सः भगवान् सर्वशक्तिमान् जगत्कारणभूतः। अत एव तज्जलान् इति शान्त उपासीत इत्युच्यते। परमात्मनः सकाशादेव इदं सर्वं जायते। स एव जगतः कर्ता। तु कामयत बहुस्यां प्रजायेति सतपोतप्यत सतपस्तत्वा इदं सर्वमसृजत। इदं सर्वमसृजत इति इदं सर्वं जगत् सर्वं स एव सृष्टवान्। कीदृशः सः? सर्वशक्तिमान् जगत्कारणभूतः परमेश्वरः। एवञ्च तस्य सृष्टिरपि जीविनां कर्मफलानुसारमेव। यादृशं कर्म तादृशं फलं, यादृशं फलं तादृशं जन्म इत्येवं रीत्या। एवं सः स्वतन्त्रः परमात्मा स्वातन्त्र्येण सृजति, यथा कथञ्चित् सृजति इति न। धाता यथा पूर्वमकल्पयते, पूर्वं यथा आसीत् तथैव सृजति। पूर्वं यथा आसीत् तथैव सः परमात्मा जगतः सृष्टिं करोति। एवञ्च जगत् सृष्टं, जगतः सृष्टिकर्ता स एव। सर्वमपि चराचर जङ्गमादिकं सर्वमपि तस्यैव सृष्टि। यदि सृष्टं जगत् नैव रक्षितं तर्हि अधर्माभिभवो भवति। एवञ्च लोकव्यवस्था दुष्यति। अतः धर्मसंस्थापनं कर्तव्यं, स्थित्यर्थं धर्मस्थापनं कर्तव्यं। तच्चिकीर्षु, जगतः स्थितिं चिकीर्षुः इत्यनेन धर्मस्थापनं चिकीर्षुः। यतः धर्मो रक्षति रक्षितः। धर्मस्य रक्षणेनैव जगतः रक्षणमपि भवति। अतः लोके धर्मस्य रक्षणं, धर्मस्य स्थितिः अपेक्षित एव। तन्विना लोकव्यवस्थायाः सम्भवः नास्ति। तस्मात् लोकस्थित्यर्थं धर्मरक्षणं, धर्मस्य उपदेशः अत्यावश्यकः इति कृत्वा तस्य स्थितिं चिकीर्षुः। अत्र श्रुतिरपि तैत्तिरीयके ऋतञ्च सत्यञ्च अभिधात् तपसो अध्यजायत इति जगतः व्यवस्थायाः धर्माधीनत्वं प्रतिपादितमेव। एवं महाभारते धारणात् धर्म इत्याहुः। धर्मो धारयते प्रजाः, स स्याद्धारणसंयुक्तः सधर्म इति निश्चयः। सधर्म इति निश्चयः। मरीच्यादीन् प्रजापतीन् इत्युक्ते मरीचि इत्यादयः ब्रह्मणः मानसपुत्राः। आद्य प्रजापतयः मरीचि, अत्रि, अंगिरसः, पुलस्त्यः, पुलः, क्रतुः, वसिष्ठः, भृगुः, दक्षः। एते प्रजापतयः। प्रजानां पतिः इति प्रजापतिः। प्रवृत्तिलक्षणं धर्मम् एतेषां कृते ग्राहयामास। मरीच्यादीन् सृष्ट्वा तेषां कृते ग्राहयामास। अत्र प्रवृत्तिलक्षणो धर्मः इत्युक्ते यज्ञ दान तप अग्निहोत्र विवाह
वर्णाश्रम धर्मानुष्ठानं लोकसंग्रहः इत्यादिकं सर्वम् अत्र कर्मप्रधानभूत धर्मं कर्मप्रधानभूतं धर्मं ग्राहयामास प्रवृत्तिरूपम् प्रवृत्तिलक्षणः धर्मः कर्मप्रधानः अभ्युदयसाधनभूतः अभ्युदयसाधनपरः एवञ्च लोकात् लोकान्तरगमनादिकं वा स्वर्गादिप्राप्तिलक्षणं वा दानधर्मादिरूपं वा कर्मप्रधानरूपम् प्रवृत्तिलक्षणो धर्मः इत्युक्तम् एवञ्च अत्र गीतायामेव इदमुक्तं सहयज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वमेषवोस्त्विष्टकामधुक् इति एवं तैत्तिरीय उपनिषदि अपि सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः इत्यादयः प्रवृत्तिधर्मस्यैव निरूपणं कुर्वन्ति ततः अन्यांश्च सनकसनन्दादीन् उत्पाद्य निवृत्तिलक्षणं धर्मं ज्ञानवैराग्यलक्षणं ग्राहयामास अनन्तरं सः प्रवृत्तिलक्षणं धर्मं यदा मरीच्यादीन् सृष्ट्वा तेषां कृते उपदिष्टवान् ततः इति अन्यांश्च अन्ये ये सन्ति सनकसनन्दादयः सनकसनन्द सनत्कुमार सनातनादयः एतान् उत्पाद्य निवृत्तिलक्षणं धर्मं ग्राहयामास तेषां कृते प्रवृत्तिलक्षणम् एतेषां कृते च निवृत्तिलक्षणं ज्ञानवैराग्यरूपं निवृत्तिलक्षणं धर्मं ग्राहयामास उपदिष्टवान् एवञ्च ज्ञानवैराग्यरूपो हि निवृत्तिधर्मः यत्र न केवलं कर्मत्यागः अपि तु आत्मविचारः ब्रह्मज्ञानं वैराग्यं शमदम उपरति तितिक्षा समाधान मुमुक्षुत्वादयः सन्ति आत्मविचारः इत्यनेन आत्मनः विषयक चिन्तनं विना अन्यत् चिन्तनं नास्ति केवलम् आत्मतत्त्वस्यैव चिन्तनं यत्र क्रियते एवञ्च ब्रह्मज्ञानं ब्रह्मैव सत्यम् इतरत् सर्वं मिथ्या इत्येवं रीत्या स्पष्टरूपेण ज्ञानम् एवञ्च तत्त्वमस्यादि वाक्यजनितज्ञानं यद्भवति ब्रह्मसाक्षात्कारः अखण्डाकारवृत्तिरित्युच्यते तादृशं ज्ञानम् एवं तादृशज्ञाने यः रमति एवं वैराग्यं जगतः विषये आत्मस्वरूपभिन्नविषयेषु परब्रह्मस्वरूपभिन्नविषयेषु वैराग्यम् अनिच्छा इत्येवं रीत्या अंतरिन्द्रिय बाह्येन्द्रियादि निग्रहः शरीरे सुखदुःखादीनां समत्वभावना एवं शीतोष्णादि द्वन्द्वसहिष्णुता एवं परमात्मनि चित्तस्य समाधानम् एवं मोक्षे एव इच्छा तादृशधर्मं वेदोक्तं ज्ञानवैराग्यलक्षणम् उपदिदेश